श्री उच्छिष्टगणेशकवचम् देव्युवाच। देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक, विना ध्यानं विना मन्त्रं विना होमं विना जपं, येन स्मरणमात्रेण लभ्यते चाशुचिन्तितं, तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच। शृणु देवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्, उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम्, अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम्, एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे, सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले, सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत्। स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये, दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये, सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति, निन्दकाय कुशिष्याय खलाय कुटिलाय च, दुष्टाय परशिष्याय घातकाय शठाय च, वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च, अशक्ताय च क्रूराय गुरुद्रोह हरताय च, न दातव्यं न दातव्यं न दातव्यं कदाचन, गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः, तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति, गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम्, देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः, आकाशे च फलं प्राप्तं नान्यथा वचनं मम, एषा राजवती विद्या विना पुण्यं न लभ्यते, अथ वक्ष्यामि देवेशे कवचं मन्त्रपूर्वकम्, येन विज्ञातमात्रेण राजभोगफलप्रदम्, ऋषिर्मे गणकः पातु शिरसि च निरन्तरम्, त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे, हृदये पातु मां नित्यमुच्छिष्टगणदेवता, गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः, कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा, पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः, शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं, हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके, उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने, पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु, भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः, तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके, गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके, सर्वकामश्च घृतपातो पातु मां च करद्वये, उच्छिष्टाय च हृदये वह्निबीजं तथोदरे, मायाबीजं तथा कट्यां द्वावोरो सिद्धिदायकः, जङ्घायां गणनाथश्च पादौ पातु विनायकः, शिरसः पादपर्यन्तमुच्छिष्टगणनायकः, आपादमस्तकान्तं च उमापुत्रश्च पातु मां, दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके, अहर्निशं च मां पातु मदचञ्चललोचनः, जले नले च संग्रामे दुष्टकारागृहे वने, राजद्वारे घोरपथे पातु मां गणनायकः, इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम्, त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः, बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः, सर्वसिद्धिप्रदं देवे कवचं मृद्धिसिद्धिदम्, एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम्, इदं रहस्यं कवचमुच्छिष्टगणनायकम्, सर्ववर्मसु देवेशि इदं कवचनायकम्, एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते, धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम्, शिवपुत्रः सदा पातु पातु मां सुरार्चितः,
गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु पालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिकाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षणगणनायकः दिव्यौषधि समुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्ष गणाध्यक्षो रुद्राक्षण गणे देवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्च तुर्वक्त्रः षडानन गणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु मां अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूपतिस्त्वं च लभते सांगतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसाह्याह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवानले रण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसगेगभये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जनमान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च
लभते सकलसौख्यं शक्तिपुत्रप्रसादात्। श्रीहरिद्रा गणेश कवच। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धेकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरा रोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायान्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्येर सदा लापैर्यत्रायुर्व्ययतामि यात्। श्रीगणपतिरक्षा कवचम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं। गणपतिं निधिपतिं सर्वजनलोकनायकं। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनम्। वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनम्। लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्तिं कामपूर्तिं चराचर हृदयस्पन्दनम्। मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम्। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगी जनात्मकारकं। शिवानन्दं पराद्वन्द्वं भावप्रद प्रेमधारकं। विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं। ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं। पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मकं। विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं। विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम्। अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वां। देव्युवाच
देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चाशु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशे कवचं मन्त्रपूर्वकम् येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरम् त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृतपातो पातु मां च करद्वये उच्छिष्टाय च हृदये वह्नि बीजं तथोदरे माया बीजं तथा कट्यां द्वावोरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवे कवचं मृद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां
सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु बालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिकाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षणगणनायकः दिव्यौषधि समुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिका गणनायकः तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्ष गणाध्यक्षो रुद्राक्षण गणेदेवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडानन गणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूपतिस्त्वं च लभते साङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसाह्याह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवानले रण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसगेगभये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जनमान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् श्रीहरिद्रा गणेश कवचम्
ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धेकरं साक्षात् सर्वपापविमोचनं सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरा रोगा ये चान्ये गुह्यकादयः पठनाद्धारणादेव नाशमायान्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्येर सदालापैर्यत्रायुर्व्ययतामियात् श्रीगणपतिरक्षा कवचम् पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनम् वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्तिं कामपूर्तिं चराचर हृदयस्पन्दनम् मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रद प्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मकं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वां देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं
येन स्मरणमात्रेण लभ्यते चाशु चिन्तितम् तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चारणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यक् जपं चरेत् स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोह हरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशे कवचं मन्त्रपूर्वकम् येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरम् त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च हृतपातो पातु मां च करद्वये उच्छिष्टाय च हृदये वह्नि बीजं तथोदरे माया बीजं तथा कट्यां द्वावूरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु माम् दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवे कवचं मृद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः
पंचमोदकरः पातु पातु मां पार्वती सुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु पालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिकाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षणगणनायकः दिव्यौषधि समुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्ष गणाध्यक्षो रुद्राक्षण गणे देवतः नवरत्न गणेशश्च आदिदेवो गणेश्वरः पंचाननश्चतुर्वक्त्रः षडानन गणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु मां अंतरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु मां बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूपतिस्त्वं च लभते सांगतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसाह्याह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवानले रण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसगेगभये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जनमान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् श्रीहरिद्रागणेशकवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये
पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठेन्नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धेकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडाज्वरा रोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायान्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्येरसदालापैर्यत्रायुर्व्ययतामियात्। श्रीगणपतिरक्षा कवचम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं। गणपतिं निधिपतिं सर्वजनलोकनायकं। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनम्। वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनम्। लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्तिं कामपूर्तिं चराचर हृदयस्पन्दनम्। मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम्। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगी जनात्मकारकं। शिवानन्दं पराद्वन्द्वं भावप्रद प्रेमधारकं। विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं। ततश्च बल्लालेश्वरम् अस्तिवरदविनायकं। पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मकं। विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं। विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम्। अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम्। देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक। विना ध्यानं विना मन्त्रं विना होमं विना जपं। येन स्मरणमात्रेण लभ्यते चाशुचिन्तितं। तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो।
ईश्वर उवाच शृणु देवे प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे च रणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत् स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वरघ्नाय ब्राह्मणी गमनाय च अशक्ताय च क्रूराय गुरुद्रोहहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सच्छिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशे कवचं मन्त्रपूर्वकम् येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरम् त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतेश्वरः परः पातु आस्यं जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षेत् तथा त्वग्रे च पृष्ठके सर्वकामश्च घृतपातो पातु मां च करद्वये उच्छिष्टाय च हृदये वह्नि बीजं तथोदरे माया बीजं तथा कट्यां द्वावोरो सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथाकाशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतम् त्रैलोक्ये सततं पातु द्विभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवे कवचं मृद्धिसिद्धिदम् एकान्ते प्रजपेन मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकम् सर्ववर्मसु देवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणाम् शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः
गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु पालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनास्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदेवतः वामाङ्गे सुन्दरी युक्तः पातु मां मनमथ प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिकाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रवालगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षणगणनायकः दिव्यौषधि समुद्भूतो गणेशाश्चिन्तितः प्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्ष गणाध्यक्षो रुद्राक्षणगणे देवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्च तुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां ऋषिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णुशिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भूपतिस्त्वं च लभते सांगतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसाह्याह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवानलेरण्ये सिन्धुतीरे सरित्तटे श्मशाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवम् सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसगेगभये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत् अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेद्गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमरहस्यं देवदेवार्चनं च कवच परमदिव्यं पार्वती पुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् श्रीहरिद्रागणेशकवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्
सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रः कटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं प्रपठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं। सर्वसिद्धेकरं साक्षात् सर्वपापविमोचनं। सर्वसम्पदप्रदं साक्षात् सर्वदुःखविमोक्षणं। सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं। ग्रहपीडा ज्वरा रोगा ये चान्ये गुह्यकादयः। पठनाद्धारणादेव नाशमायान्ति तत्क्षणात्। धनधान्यकरं देवे कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्येरसदालापैर्यत्रायुर्व्ययतामियात्। श्रीगणपतिरक्षा कवचम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं। गणपतिं निधिपतिं सर्वजनलोकनायकं। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनम्। वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनम्। लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्तिं कामपूर्तिं चराचर हृदयस्पन्दनम्। मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम्। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगी जनात्मकारकं। शिवानन्दं पराद्वन्द्वं भावप्रद प्रेमधारकं। विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं। ततश्च बल्लालेश्वरम् अस्तिवरदविनायकं। पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मकं। विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं। विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम्। अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम्।